శ్రీగురుభ్యో నమః. జ్ఞానానందమయం దేవం నిర్మలస్ఫటికాకృతిం ఆధారం సర్వవిద్యానాం హయగ్రీవముపాస్మహే. తర్కభాష్యాయాం ద్వితీయకక్ష్య. ఉపోద్ఘాత శ్లోకాదనంతరం శాస్త్ర ప్రతిపాద్య విషయం తత్ఫలంచ నిరూప్య ఇదానీం శాస్త్రప్రవృత్తిం ప్రతిపాదయతి. ఉద్దేశలక్షణపరీక్షా విచారః. నచ ప్రమాణాదీనాం తత్వజ్ఞానం సమ్యగ్జ్ఞానం తావద్భవతి యావత్ ఏతేషాం ఉద్దేశలక్షణపరీక్షాః న క్రియంతే. యదాహ భాష్యకారః త్రివిధా చ అస్య శాస్త్రస్య ప్రవృత్తిః ఉద్దేశః లక్షణం పరీక్షా చేతి. ఉద్దేశస్తు నామమాత్రేణ వస్తు సంకీర్తనం. తశ్చ అస్మిన్నేవ సూత్రే కృతం. లక్షణంతు అసాధారణధర్మవచనం. యథా గోః సాస్నాదిమత్వం. యథా లక్షితస్య ఏతత్ లక్షణం ఉపపద్యతే న వా ఇతి విచారః పరీక్షా. తేన ఏతే లక్షణపరీక్షే ప్రమాణాదీనాం తత్వజ్ఞానార్థం అవశ్యకర్తవ్యే. ఇది తర్కభాషా పాఠగ్రంథः. ఇదానీం కేశవమిశ్రः తర్కభాషా నామక ప్రకరణగ్రంథే న్యాయదర్శనానుగుణ షోడశ పదార్థానాం నిరూపణం సంగ్రహేణ కర్తుం బాలానాం కేవలం అల్పప్రయత్నేన గ్రహీతుం తర్కభాషా నామక గ్రంథం ఆరభ్యతే. తత్ర ప్రమాణ ప్రమేయ సంశయ ప్రయోజన దృష్టాంత సిద్ధాంత అవయవ తర్క నిర్ణయ వాద జల్ప వితండా హేత్వాభాస ఛల జాతి నిగ్రహస్థానానాం తత్వజ్ఞానాత్ నిశ్రేయసాధిగమః ఇతి న్యాయదర్శనే గౌతమమహర్షిణా శాస్త్రమారబ్ధం. అత్ర ప్రమాణాదయః షోడశ పదార్థాः వర్తంతే. తేషాం తత్వజ్ఞానాత్, తత్వజ్ఞానం నామ సమ్యజ్ఞానం ఇది వివృణోతి. అత్ర తత్వతో గ్రహణం, తద్గతధర్మః తత్వం, తద్గతధర్మపురస్కారేణ తత్తత్పదార్థస్య గ్రహణం తత్వతో గ్రహణమిత్యుక్తం. ఇతః పూర్వముక్తం భాష్యానుసారేణ కిం పునస్తత్వం ఇత్యుక్తే సతశ్చ సద్భావః అసతశ్చ అసద్భావః. సత్ సదితి గృహ్యమాణం యథాభూతం అవిపరీతం తత్వం భవతి. అసచ్చ అసదితి గృహ్యమాణం యథాభూతం అవిపరీతం తత్వం భవతి ఇది భాష్యకృతా తత్వశబ్దార్థః ప్రతిపాదితः. తత్సర్వం సంగృహ్య అత్ర తత్వజ్ఞానం ఇత్యుక్తే సమ్యజ్ఞానం ఇది వివ్రియతే. పదార్థాः సత్పదార్థాः అసత్పదార్థాः ఇది ద్విధా విభజ్యంతే. సత్పదార్థాः నామ సన్ इति यः पदार्थः गृह्यते, वर्तते इति यः पदार्थः गृह्यते, अस्ति इति यः पदार्थः गृह्यते इन्द्रियेण, ते पदार्थाः सर्वे सत्पदार्थाः भावपदार्थाः इत्यर्थः. यः पदार्थः नास्ति, अत्र नास्ति,
इदानीं नास्ति इति व्यवह्रियते ते पदार्थाः सर्वे असत्पदार्थाः। अत्र कक्ष्यायां 15 विद्यार्थिनः वर्तन्ते। केवलं 6 जनाः 10 जनाः वा उपस्थिताः भवन्ति। एते सर्वे सत्विद्यार्थिनः सन्तः विद्यार्थिनः। तद्वत् वर्तमानपदार्थाः इन्द्रियैः गृह्यमाणाः पदार्थाः सत्पदार्थाः। ये अन्ये अत्र न वर्तन्ते, इदानीं न वर्तन्ते, ते सर्वे असत्पदार्थाः असद्विद्यार्थिनः अवशिष्टाः। तद्वत् सत्पदार्थस्य सत्त्वेन ग्रहणम् अवर्तमानस्य असत्पदार्थस्य अवर्तमानत्वेन ग्रहणम् इति यः विभागः वर्तते स एव पदार्थेषु सत्पदार्थ असत्पदार्थरूपेण व्यवह्रियते। इदानीं सत्पदार्थः सत्त्वेन गृह्यते। सन् इति वर्तमानः पदार्थः सत् सत् इति व्यवह्रियमाणः पदार्थः सत् सत् इति गृह्यते। इत्युक्ते तत्र अयं पदार्थः वर्तते, अस्मिन् पदार्थे अयं धर्मः वर्तते इत्येवं रीत्या धर्मपुरस्कारेण धर्मिग्रहणं तत्त्वग्रहणम् इत्युच्यते। एवं रीत्या सर्वे पदार्थाः तत्तत् धर्मपुरस्कारेण गृह्यन्ते चेत् ते अन्यपदार्थव्यावृत्या स्वतः गृह्यन्ते इति कृत्वा पदार्थैः परस्परं भ्रमो न भवति, साङ्कर्यं न भवति। एवञ्च तत्तत्पदार्थस्य तत्त्वतो ग्रहणमित्येतत् ज्ञानं भवति। एवं समेषां पदार्थानां ज्ञाते तत्र अन्यतमस्य आत्मनः ग्रहणं तस्य साधनम् अनुभवः इत्येतत् तत्त्वज्ञानं भवति। आत्मविषयकतत्त्वज्ञानं तद् निःश्रेयससाधकं भवति। अवशिष्टं सर्वमपि लौकिकम् इति कृत्वा प्रथमसूत्रे 16 पदार्थानां तत्त्वज्ञानात् निःश्रेयसाधिगमः इत्ययमंशः निरूपितः। अनन्तरं तत्र पदार्थाः 16 इति उक्तं। सूत्रे के ते पदार्थाः इत्युक्ते प्रमाणं, प्रमेयं, संशयः, प्रयोजनम् इत्येवं रीत्या 16 पदार्थानां नामानि उल्लिखितानि। एवञ्च प्रमाणादीनां तत्त्वज्ञानम् आवश्यकमित्युक्ते तेषां नामशः ग्रहणं विना, तत्र विभागं विना, तेषाम् असाधारणधर्मनिरूपणं विना तत्त्वज्ञानं भवितुं नार्हति इति वदति। तत्र भाष्यकारस्यापि वचनम् एकं प्रमाणयति। भाष्यकारः वदति त्रिविधा च अस्य शास्त्रस्य प्रवृत्तिः। अस्य न्यायशास्त्रस्य प्रवृत्तिः कथं भवति, प्रसारः कथं भवति इत्युक्ते त्रिधा भवति। कथम्? उद्देश, लक्षण, परीक्षाभेदेन। तत्र उद्देशः इति कश्चन प्रकारः, लक्षणम् इति कश्चन प्रकारः, परीक्षा इति कश्चन प्रकारः। एवं रीत्या अत्र शास्त्रे पदार्थाः सर्वे उद्दिश्यन्ते, लक्ष्यन्ते, परीक्ष्यन्ते। इत्युक्ते उद्देशः इत्युक्ते नाम्ना पदार्थसङ्कीर्तनं, नाममात्रेण पदार्थसङ्कीर्तनम् उद्देशः। पदार्थाः अत्र उद्दिश्यन्ते। प्रथमसूत्रे सूत्रकृता गौतममहर्षिणा प्रमाणादयः पदार्थाः नामशः उद्दिष्टाः। प्रमाण, प्रमेय, संशय, प्रयोजन, दृष्टान्त, सिद्धान्त, अवयव, तर्क, निर्णय, वाद, जल्प, वितण्डा, हेत्वाभास, छल, जाति, निग्रहस्थानानां तत्त्वज्ञानात् निःश्रेयसाधिगमः इति सूत्रयन् सूत्रकारः महर्षिः समेषां पदार्थानां नाम्ना संकीर्तनं कृतवान्। एवञ्च पदार्थाः सर्वे उद्दिष्टाः इति प्रथमप्रकारः शास्त्रप्रवृत्तौ। अनन्तरम् उद्दिष्टानां पदार्थानां लक्षणशः निरूपणं कर्तव्यं।
लक्षणं नाम किम् इत्युक्ते पदार्थे अनेकाः धर्माः भवन्ति, अन्येन पदार्थेन सह समानाः धर्माः भवन्ति, ते सर्वे साधारणधर्माः। इदानीं पदार्थाः इत्युक्ते अनेके पदार्थाः वर्तन्ते, प्रमाणमपि पदार्थः, प्रमेयमपि पदार्थः, संशयोऽपि पदार्थः। एवं रीत्या सर्वेषु पदार्थत्वम् इति धर्मः वर्तते, सः साधारणो धर्मः। प्रमाणेषु प्रमाणत्वम् इति धर्मः वर्तते, स धर्मः प्रमेयेषु न भवति। प्रमेयेषु प्रमेयत्वम् इति धर्मः भवति, स धर्मः प्रमाणेषु वा इतरेषु वा न भवति। एवञ्च इतरेषु पदार्थेष्वपि अनेन सह वर्तमानः पदार्थत्वम् इति धर्मः साधारणो धर्मः। तत्र तत्र पदार्थे वर्तमानः प्रत्येको धर्मः प्रमाणत्वं, प्रमेयत्वं, संशयत्वं, प्रयोजनत्वम् इत्यादिकं विशेषो धर्मः इति वक्तव्यम्। एवञ्च विशेषधर्मः असाधारणधर्मशब्देन उच्यते। असाधारणधर्मस्य निरूपणमेव लक्षणकरणम् इति व्यवह्रियते। एवञ्च उद्दिष्टस्य पदार्थस्य लक्षणं वक्तव्यम् इत्युक्ते तत्र वर्तमान असाधारणधर्मः प्रतिपादनीयः इति। यथा गोः सास्नादिमत्वम्। गौः इति कश्चन पदार्थः वर्तते, तस्य लक्षणं वक्तव्यं। गवि पशुत्वं वर्तते, अतः सर्वेषु पशुषु वर्तमानो धर्मः सः साधारणधर्मः। सः धर्मः पशोः पशुत्वं लक्षणं न भवति। इदानीं सः गौः इत्युक्ते गौः अथवा गवि वर्तमानः असाधारणधर्मः तस्य लक्षणत्वेन स्वीकर्तव्यः, निरूपणीयः। किमस्ति इत्युक्ते सास्नादिमत्वम्। कण्ठस्य अधोभागे लम्बमानचर्म यद्भवति तस्य सास्ना इति व्यवहारः। तद् गोरेव भवति, गोभिन्न जन्तोः न भवति। अजादीनाम् अश्वादीनां सास्ना न भवति, अतः यस्याः सास्ना भवति सा गौः इति व्यवह्रियते। एवञ्च सास्नामत्वं, सास्ना आदिमत्वम् इत्युक्तम्, अथवा सास्नावत्वं। शृङ्गद्वयं भवति, चतुष्पादः, अनन्तरं लाङ्गूलः इत्यादिकं सर्वं गविवर्तमान अवयवसन्निवेशाः। तत्र सास्ना इत्यस्य प्रत्येकशः गविवर्सत्वात् गोः इदं लक्षणं भवतु, अयम् असाधारणधर्मो भवतु इति कृत्वा सास्नादिमती गौः इति लक्षणमुच्यते। एवञ्च गौः इति नाम्ना निर्देशः कृतः, अनन्तरं गोः सास्नावत्वम् इति लक्षणमुक्तं। तदनन्तरं उक्तं लक्षणम् अस्मिन् पदार्थे सङ्गच्छते वा, अपरस्मिन्नपि पदार्थे अति वर्तते वा इति विचारणीयं। तादृशविचारः परीक्षा इत्युच्यते। यथा लक्षितस्य एतद् लक्षणम् उपपद्यते न वा इति विचारः परीक्षा इत्युच्यते। इदानीम् अस्य इदं लक्षणं पृथिवी इत्यस्ति, गन्धवत्वं पृथिवीलक्षणम् इत्युक्तम्। एवञ्च गन्धवत्वं पृथिव्यामेव वर्तते वा, पृथिवी इतर पदार्थान्तरेष्वपि वर्तते वा इत्यादि विचारः यः भवति, तस्य पृथिव्यां गन्धो अस्ति वा न वा, पृथिव्यामेव गन्धो अस्ति वा, पृथिवी इतरेषु अन्यपदार्थेषु गन्धो अस्ति वा इत्यादयः विचाराः ये भवन्ति ते सर्वे परीक्षाः इत्युच्यन्ते। एवं रीत्या सर्वे पदार्थाः तत्तन्नाम्ना व्यपदेष्टव्याः। तस्य व्यपदेशस्य उद्देशः इति नाम उद्दिष्टस्य पदार्थस्य विभागः कर्तव्यः, विभक्तस्य पदार्थस्य लक्षणं वक्तव्यं, लक्षितस्य पदार्थस्य परीक्षा कर्तव्या इत्येवं रीत्या त्रिविधा च अस्य शास्त्रस्य प्रवृत्तिः उद्देशः, लक्षणं, परीक्षा च इत्याह भाष्यकारः वात्स्यायनः। तदेव प्रमाणयन् वदति, प्रमाणादीनां तत्त्वज्ञानं तावद्भवति यावत् एतेषाम् उद्देशलक्षणपरीक्षाः क्रियन्ते, यावता न क्रियन्ते तावता न गृह्यन्ते, तत्त्वज्ञानं न गृह्यते इत्यर्थः। एवञ्च उद्देश, लक्षण,
परीक्षाभिः एकैकस्य पदार्थस्य निरूपणम् अस्मिन् शास्त्रे क्रियते, अस्य शास्त्रस्य एवं प्रवृत्तिर्भवति इति शास्त्रगतिं वदति प्रथमम्। अनन्तरम् एकैकस्य पदार्थस्य प्रतिपादनम् एवं रीत्या उद्देशलक्षणपरीक्षाभिः क्रियते। प्रथमसूत्रे एव उद्देशः कृतः, इतः परं लक्षणं वक्तव्यम् इति कृत्वा प्रमाणादीनां षोडशपदार्थानाम् एकैकस्य लक्षणमुच्यते, परीक्षा च निरूप्यते। अत्र षोडशपदार्थेषु केवलं प्रमाणपदार्थस्य लक्षणपरीक्षाविचारः अस्माकं पाठ्यक्रमे वर्तते। तावत्पर्यन्तमेव वयं पठामः। भवतु। इदानीं प्रमाणम्। किं नाम प्रमाणम् इत्युक्ते प्रमाणस्य लक्षणमुच्यते, तस्य किं फलमिति च उच्यते। तत्रापि प्रथमम् उद्दिष्टस्य प्रमाणस्य तावत् लक्षणमुच्यते। सर्वे पदार्थाः नाम्ना उल्लिखिताः इत्युक्ते उद्दिष्टाः, तेषु प्रमाणम् इति प्रथममुद्दिष्टम्। किमर्थं प्रमाणमिति प्रथममुद्दिष्टम् इत्युक्ते प्रमाणं विना प्रमेयं न गृह्यते। प्रमेयं प्रमाणम् इति पदद्वयम् अत्र उल्लिख्यते। तत्र किं प्रमाणं किं प्रमेयम् इति तत्तत् लक्षणम् अनन्तरमुच्यते। तयोः मध्ये प्रमाणप्रमेययोर्मध्ये किमर्थं प्रमाणस्य प्रथममुद्देशः, प्रमेयम् इति किमर्थं प्रथमं नोद्दिष्टं। प्रमाणप्रमेय इति सूत्रापेक्षया प्रमेयप्रमाणसंशयप्रयोजन इति किमर्थं सूत्रकारः न अकरोत् इत्युक्ते प्रमेयस्य सिद्धिः प्रमाणाद् भवति। मानाधीना मेयसिद्धिः, मानं नाम प्रमाणं, मेयं नाम प्रमेयम्। एवञ्च प्रमेयसिद्धिः प्रमाणाद् भवति इति कृत्वा प्रथमं मेयापेक्षया मानं ज्ञातव्यम्। अतः प्रमेयापेक्षया प्रमाणं प्रथमम् उद्दिश्यते। अतः प्रथमोद्दिष्टस्य प्रथमं विचारः कर्तव्यः इति कृत्वा प्रथमं प्रमाणस्य विचारं करोति, प्रमाणस्य लक्षणं वदति, तस्य फलं किमिति च वदति। तत्रापि प्रथममुद्दिष्टस्य प्रमाणस्य तावत् लक्षणमुच्यते प्रमाकरणं प्रमाणम् इति। प्रमाकरणं प्रमाणम् इति लक्षणं। तत्र किं लक्षणं किं लक्ष्यम्, एकस्य लक्षणमुच्यते, यस्य लक्षणमुच्यते तद् लक्ष्यम्। इदानीं प्रमाणम् इत्येतत् लक्ष्यं, तस्य प्रमाकरणम् इति लक्षणं। तत्र विशेषणं विशेष्यम् इति उभयं भवति। विशेष्यं सर्वथा वस्तु भवति, तत्र वर्तमानो धर्मः विशेषणं भवति। घटः इत्युक्ते घटः विशेष्यः, तत्र विशेषणं घटत्वं, स एव प्रकारः इत्युच्यते। घटत्वप्रकारकः घटविशेष्यकः बोधः घटः इति। गोत्वप्रकारकः गोविशेष्यकः बोधः गौः इति। एवञ्च पदेन विशेष्यस्य तद्गतविशेषणस्य च बोधो भवति। तदेव लक्षणत्वेन उच्यते प्रमाकरणं प्रमाणम् इत्युक्ते तत्र प्रमाणम् इत्येतत् लक्ष्यं, प्रमाकरणम् इत्येतत् लक्षणम्। एवञ्च प्रमाकरणत्वं प्रमाणस्य लक्षणम्। तत्र प्रमा इत्युक्ते किं, करणमित्युक्ते किम् इति अनन्तरं विवरणीयम्। इदानीं प्रथममुच्यते प्रमाणम् इत्येतत् लक्ष्यं, तस्य लक्षणं प्रमाकरणम् इति। तर्हि अत्र कश्चन संशयः, ननु प्रमायाः करणं चेत् प्रमाणं, तर्हि तस्य फलं वक्तव्यं करणस्य फलवत्वनियमात्। कश्चन पृच्छति, भोः प्रमायाः करणं प्रमाणम् इति उक्तं किल, प्रमाणं लक्ष्यं प्रमाकरणं लक्षणमित्युक्तं किल, तत्र सर्वथा करणमित्युक्ते साधनमित्यर्थः।
साधनमेकं भवति इत्युक्ते तेन साध्यं किञ्चित् भवति, तत् साध्यमेव फलं भवति, साधनं तु करणं भवति। एवञ्च प्रमाकरणम् इति कथनात् प्रमायाः किञ्चित् साधकं यद्भवति तद् प्रमाणम् इति अर्थः गृह्यते। एवञ्च अस्य प्रमाकरणस्य किं फलम् इत्युक्ते प्रमैव फलम् इति वदति। सत्यं वक्तव्यं, सर्वत्र साधनं सफलं भवेत्। एकं साधनमस्ति इत्युक्ते तस्य इदं फलम्, अनेन साधनेन इदं साध्यम् इति निर्देशो नास्ति चेत् इदं तस्य साधनमिति वक्तुं न शक्यते। अतः प्रमाणम् इत्येतत् प्रमाकरणम् इति निर्वचनात् लक्षणात् तस्य करणस्य साधनस्य किं फलम् इत्युक्ते वक्तव्यं। सत्यं प्रमैव फलं साध्यमित्यर्थः। प्रमाकरणम् इत्युक्ते प्रमायाः साधनम् इत्यर्थः। एवञ्च प्रमाणं प्रमायाः साधनं भवति इत्युक्ते साध्यं प्रमा भवति, तदेव फलं। येन यत् साध्यते तदेव फलं। कथम् इत्युक्ते यथा छिदाकरणस्य परशोः छिदैव फलं। छिदाकरणं छेदनं क्रियते। इदानीं परशुः किं करोति? छेदनं करोति। एवञ्च छेदनस्य साधनं परशुः। अस्य किं फलम् इत्युक्ते छेदनमेव फलं। परशुः वर्तते इत्युक्ते वृक्षं छिनत्ति, शाखां छिनत्ति। एवञ्च छेदनार्थं साधनत्वेन उपयुज्यमानः परशुः किं साधयति? तस्य किं साध्यं, किं फलम् इत्युक्ते छेदनमेव फलम्। एवञ्च छिदाकरणस्य परशोः यथा छेदनं फलं तद्वत् प्रमाकरणस्य प्रमाणस्य प्रमैव फलम् इति प्रमायाः साध्यत्वेन प्रमाणम् उक्तम्। प्रमाणं प्रमासाधनम्। एवञ्च साध्यं प्रमा भवति। तर्हि का नाम प्रमा इति वक्तव्यम्। अनन्तरं किन्नाम करणम् इति च वक्तव्यम्। तस्य लक्षणमुच्यते। का पुनः प्रमा यस्याः करणं प्रमाणम्? प्रमायाः करणं प्रमाणम् इत्युक्ते प्रथमं प्रमा इति न ज्ञायते चेत् प्रमायाः करणं किम् इति न ज्ञायते। अतः प्रमा प्रथमं वक्तव्या। अनन्तरं प्रमायाः ज्ञानं यदा जायते तदा तस्याः करणमित्युक्ते करणं नाम किम् इति करणज्ञानम् अपेक्ष्यते इति कर्तव्यताकाङ्क्षा इत्युच्यते। एकैकस्य पदार्थस्य एकैकेन परशुना छेदनं कर्तव्यम् इत्युक्ते प्रथमं परशुरिति ज्ञातव्यं, छेदनमिति ज्ञातव्यं, छेद्यः वृक्षः अपि ज्ञातव्यः। एवं रीत्या अत्र प्रमा इत्युक्ते ज्ञाते चेत् अनन्तरं प्रमाकरणं किमिति ज्ञायते। तदर्थम् आपतितम् आकाङ्क्षितं प्रमालक्षणम् इदानीं निरूप्यते, उच्यते। यथार्थानुभवः प्रमा। प्रमा इत्युक्ते यथार्थ अनुभवः। अनुभवः इति विशेष्यं, यथार्थः इति विशेषणं। यथार्थश्च असौ अनुभवश्च यथार्थानुभवः। यथार्थः इत्युक्ते अर्थम् अनतिक्रम्य यथार्थः। अर्थो नाम पदार्थः। पदार्थः यथा वर्तते तद्वदेव गृह्यते चेत् तद्ग्रहणं यथार्थग्रहणं भवति। अनुभवो नाम इन्द्रियजन्य ज्ञानम् अनुभवः। चक्षुषा घटः दृश्यते। यथा घटः वर्तते तथैव दृश्यते चेत् नीलो घटः, रक्तो घटः इति तत्तद्धर्मपुरस्कारेण तद्धर्मिग्रहणं चक्षुषा यदा भवति सः अनुभवः इत्युच्यते। वस्तु यथा वर्तते तद्वदेव मया वस्तु गृह्यते चेत् यथार्थ अनुभवः इत्युच्यते। एवञ्च यथार्थानुभवः प्रमा। यथार्थश्च असौ अनुभवश्च यथार्थानुभवः इत्युच्यते। तर्हि प्रमायाः लक्षणमुक्तम् इदानीं। यथार्थानुभवः प्रमा इत्युक्त्वा यत् यथार्थानुभवं जनयति, यथार्थानुभवस्य यत् कारणं भवति तत् प्रमाणम् इत्युच्यते। इदानीम् अत्र घटः वर्तते, अयं घटः इति मया गृहीतः, तस्य अनुभवस्य यथार्थत्वात् अयं घटः इति ज्ञानं यथार्थानुभवो जातः।
तत् कथं जातम् इत्युक्ते चक्षुषा मया ग्रहणात् दर्शनात्। एवञ्च चक्षुः अयं घटः इति ज्ञानजनकः, अतः तद् साधनं करणम् इत्युच्यते। विना चक्षुः घटे सत्त्वेपि अयं घटः इति ज्ञानं न जायते। कश्चन अन्धः भवति, तस्य पुरतः घटं स्थापयित्वा कः अयम् इत्युक्ते तस्य अनुभवो न भवति। अतः इन्द्रियम् अनुभवस्य कारणं जातमिति कृत्वा चक्षुरिन्द्रियं प्रमाणमित्युच्यते। चक्षुरिन्द्रियम् अत्र प्रमाणशब्देन उच्यते अयं घटः इति ज्ञाने। अनन्तरं लक्षणे यथार्थानुभवः प्रमा इत्युक्तं, तत्र यथार्थः अनुभवः इति पदद्वयं योजयित्वा अनुभवः इत्येतत् विशेष्यं यथार्थः इति विशेषणम् इति स्थापितं। यथार्थः इति किमर्थं वक्तव्यं? केवलम् अनुभवः इत्येव उच्यताम्, अनुभवः प्रमा इत्युच्यताम्। इत्युक्ते यदि यथार्थः इति विशेषणं न स्थाप्यते तर्हि सर्वे अनुभवाः प्रमा स्यात्, प्रमा स्युः। कथम्? अनुभवः द्विधा वर्तते, यथार्थ अनुभवः अयथार्थ अनुभवः इति। वस्तु तत्र वर्तते, रज्जुः वर्तते, अस्माभिः कदाचित् रज्जुरिति स्वीक्रियते। कुत्रचित् सम्यक् आलोकः नास्ति चेत्, कदाचित् अन्धकारे रज्जुरस्ति चेत्, वायुना इतस्ततः चलति चेत् तद्दृष्ट्वा रज्जौ सर्पः इति बुद्धिर्भवति। वस्तुतः तत्र सर्पो अस्ति वा? नास्ति। अवर्तमानस्य सर्पस्य वर्तमानत्वेन ग्रहणे सः पदार्थः, सः तज्ज्ञानं यथार्थो न भवति, अर्थमनुसृत्य न भवति। तत्र वर्तमान अर्थस्तु पदार्थस्तु रज्जुः। रज्जुः इति गृह्यते चेत् अयं यथार्थः। सर्पः इति कदाचित् साक्षात् अदर्शनात् वा अथवा आलोकाभावाद् वा भ्रान्त्या यदि स्वीक्रियते सः यथार्थो न भवति, अयथार्थः इत्युच्यते। तादृशानामपि ज्ञानानाम् अनुभवत्वात्, इन्द्रियजन्यत्वात् तेषामपि प्रमात्वं स्यात्। वस्तुतः प्रमा इत्युक्ते यथार्थ एव अनुभवः प्रमा इति भवति। यथा अयथार्थ अनुभवानां प्रमात्वं नास्ति। यदि लक्षणे यथार्थानुभवः प्रमा इति नोच्यते चेत्, केवलम् अनुभवः प्रमा इत्युच्यते चेत् अयथार्थानुभवानामपि प्रमात्वं स्यात् इति दोषः आपद्यते। केच अयथार्थाः इत्युक्ते अयथार्थानुभवः त्रिधा निरूपितः: संशयः, विपर्ययः, तर्कः इति। संशयः इत्युक्ते इदानीं रज्जुं दृष्ट्वा अयं रज्जुरेव इति न ज्ञायते, सर्प इत्येव वा न ज्ञायते। अयं रज्जुः इति निश्चयो नास्ति, अयं सर्पः इति निश्चयोपि नास्ति। रज्जुर्वा सर्पो वा इत्युक्ते अयं संशयः। इत्युक्ते उभयविध धर्मग्रहणं भवति, सर्पत्वधर्मग्रहणमपि भवति, रज्जुत्वधर्मग्रहणमपि भवति। एकत्र दूरतः स्थाणुः वर्तते, स्तम्भः, सः निश्चलः वर्तते, तं दृष्ट्वा दीर्घत्वात् पुरुष इव वर्तते इति कृत्वा स्थाणुर्वा पुरुषो वा इत्युक्ते अयं स्थाणुः अपि निश्चयो नास्ति, अयं पुरुषः इत्यपि निश्चयो नास्ति। तादृशस्थितिः संशयः इत्युच्यते। उभयकोटिक उभयधर्मक ज्ञानं। तत्र स्थाणुत्वमेव धर्मः इति नास्ति, अथवा पुरुषत्वमेव धर्मः इति वा नास्ति। तद्वत् रज्जुत्वमेव इति वा धर्मो नास्ति, सर्पत्वमेव वा धर्मो नास्ति। तादृशस्थले स्थाणुर्वा पुरुषो वा इति ज्ञानं जायते। तदपि ज्ञानम् इन्द्रियजन्यमेव भवति इति कृत्वा अनुभवः एव भवति। यथार्थपदं तत्र नास्ति चेत् एतादृश संशयज्ञानस्यापि अनुभवत्वेन स्वीकृत्य तस्यापि प्रमा इति वक्तव्यं स्यात्, प्रमात्वं स्यात्। एवं विपर्ययज्ञानस्यापि प्रमात्वं स्यात्। विपर्ययज्ञानं नाम विपरीतज्ञानं। तत्र स्थाणुरस्ति, पुरुष इति गृह्यते, रज्जुरस्ति, सर्प इति गृह्यते। तादृशज्ञानं विपरीतज्ञानं। वस्तु यथा नास्ति तद्वद् ग्रहणं,
स्थितस्य वस्तुनः अपेक्षया भिन्नस्य ग्रहणं तादृशस्य गां दृष्ट्वा अजा इति ग्रहणं गार्दभं दृष्ट्वा अश्व इति ग्रहणम् एवं रीत्या विपरीतज्ञानम् इत्युच्यते तत्। अनन्तरं तर्कज्ञानं तर्कः इत्युक्ते व्याप्यारोपेण व्यापकारोपस्तर्कः यदि इदं नास्ति तर्हि तद् नास्ति इति कथनं। वस्तुतः पर्वते वह्निर्वर्तते इति विषयः अस्माभिः चक्षुषा न दृष्टश्चेदपि वह्निजन्य धूमं दृष्ट्वा पर्वते धूमं दृष्ट्वा पर्वतो वह्निमान् इति प्रत्यक्षदर्शनात् अप्रत्यक्षस्य वह्निमत्वस्य अनुमानं। वह्निः पर्वतस्य पश्चाद्भागे वर्तते, साक्षात् चक्षुषा न गृह्यते, तथापि वह्निमान् पर्वतः इति ज्ञानं जायते। कथं ज्ञायते? वह्निना जायमानः धूमः उपरि आकाशे आगत्य अस्माभिर्गृह्यते। तेन धूमदर्शनेन अस्माभिः धूमवान् पर्वतः इति ज्ञानं प्रत्यक्षतः गृहीत्वा अनन्तरं वह्निमान् पर्वतः इति ज्ञानमपि अप्रत्यक्षस्य ज्ञानमपि अस्माभिः ऊह्यते। कथं? सोऽपि अनुभवः भवति। तत्र कश्चन वदति, पर्वते धूम एव किल दृश्यते, धूमवान् पर्वतः इत्युच्यतां, वह्निः न दृश्यते, वह्निमान् पर्वतः इति कथं उच्यते इति प्रश्नं करोति। तस्य किम् आक्षेपः कः इत्युक्ते, धूमो अस्तु पर्वते वह्निर्मास्तु इति। धूमो भवति चेत् वह्निना भवितव्यं वा इत्युक्ते इति संशयं करोति। अस्य संशयस्य अप्रयोजकशङ्का इत्युच्यते। अप्रयोजकशङ्का इत्युक्ते वह्नेः धूमस्य च सम्बन्धः कश्चन वर्तते, जन्यजनकभावः इति सम्बन्धः। वह्निः धूमं जनयति, धूमः वह्निना जायते, एवञ्च धूमः जायमानपदार्थः, तस्य कारणभूतः वह्निः इति। वह्निः जनकः धूमस्य, धूमः वह्निना जन्यः। एवं रीत्या जन्यजनकभावं यः न गृह्णाति सः पृच्छति, पर्वते धूमो भवतु वह्निना भवितव्यमिति किम् इति। वह्निः न दृश्यते, अतः वह्निमान् पर्वतः इति नाहं गृह्णामि, धूमोऽस्तु वह्निर्मास्तु इति शङ्कां करोति। तादृशशङ्का अप्रयोजकशङ्का इत्युच्यते। अप्रयोजकशङ्कायाः समाधानं तर्केण क्रियते। कश्चन आगत्य, भोः यदि वह्निर्न स्यात् तर्हि धूमोऽपि न स्यात् इति वदति। हरे मूर्ख, वह्निः नास्ति चेत् धूमः कथमागच्छति इति वक्तव्यं तस्य। परं सः किं वदति, यदि वह्निर्न स्यात् तर्हि धूमोऽपि न स्यात् इति अवर्तमानपदार्थम् आक्षिप्य वदति। यः पर्वते धूम एव वर्तते, वह्निरेव वर्तते, परम् अयं वदति वह्न्यभावः धूमाभावः। यदि वह्निर्न स्यात् इत्युक्ते यदि वह्न्यभावः स्यात् तर्हि धूमोऽपि न स्यात्, धूमाभावोऽपि स्यात् इति। वह्निधूमयोः भावपदार्थयोः स्थितौ तस्य निरूपणार्थं कश्चन आगत्य, यदि वह्न्यभावः तर्हि धूमाभावः, यदि धूमः तर्हि वह्निः इति वक्तव्ये अनुमानं, यदि वह्न्यभावः तर्हि धूमाभावः इति वक्तव्ये तर्कः, ऊहः सः। अतः अविद्यमानस्य वह्न्यभावस्य अविद्यमानस्य धूमाभावस्य च विचारं करोति। वस्तुतः तत्तत्पदार्थानां भाव एव पर्वते वर्तते, पदार्थानाम् अभावः नास्ति इति कृत्वा अविद्यमानानां पदार्थानां विचारं करोति इति कृत्वा सः तर्कः अयथार्थः भवति। यतः तत्र वह्न्यभावो नास्ति, धूमाभावोऽपि नास्ति, वह्निरस्ति, धूमोऽस्ति, भावपदार्थाः वर्तन्ते, अभावपदार्थाः न वर्तन्ते। एवञ्च अभावपदार्थान् स्वीकृत्य निरूपणावसरे स तर्कः यथार्थो न भवति, अर्थानुगुणं न भवति इति कृत्वा तस्य तर्कस्य अयथार्थत्वमुक्तं शास्त्रे। इदानीं प्रमालक्षणे केवल अनुभवः प्रमा इत्युक्ते अयथार्थानां संशयविपर्ययतर्काणामपि प्रमात्वम् अङ्गीकर्तव्यं भवेत्। तदर्थं यथार्थपदनिवेशः कृतः। इदानीं लक्षणे यथार्थः इति विशेषणं दत्तं। विशेषणस्य किञ्चित् सार्थकं स्यादिति शास्त्रनियमः। लक्षणघटितविशेषणानां
व्यभिचारवारकतया सार्थक्यं. व्यभिचारो नाम दोषः. लक्षणम् अस्ति चेत् समन्वयः, लक्षणं नास्ति चेत् व्यभिचारः इति. अन्यत्रापि लक्ष्येपि लक्षणमस्ति चेत् व्यभिचारः इत्युच्यते. लक्ष्ये लक्षणं नास्ति चेदपि व्यभिचारः इत्युच्यते. अव्याप्तिः अतिव्याप्तिः इति लक्षणदोषाः अत्र व्यभिचारपदेन निरूप्यन्ते. इदानीं तत्तद्दोषनिवारणार्थम् अतिव्याप्ति अव्याप्तिरूप व्यभिचारदोषनिवारणार्थं लक्षणे विशेषणं स्थापनीयम्. अनुभवः इति लक्षणं तस्य यथार्थः इति विशेषणम्. एवञ्च लक्षणघटकविशेषणानां व्यभिचाररूपदोषवारकतया सार्थक्यम् इति अत्र यथार्थपदं विशेषणम् अवश्यं प्रमालक्षणे स्थापनीयम्. अन्यः पृच्छति, भवतु भोः, यथार्थ इत्यस्य तावदावश्यकता अस्ति चेत् यथार्थः प्रमा इत्युच्यताम्. अनुभवः इति किमर्थम्? अनुभवः इति अपनीयताम्. यतः सर्वथा लक्षणं सूक्ष्ममेव स्यात्. सूक्ष्मस्यैव लक्षणत्वं वक्तव्यम्. अल्पाक्षरम् असन्दिग्धं सारवत् विश्वतोमुखम् इति लक्षणस्य लक्षणमुच्यते. अतः यथार्थः इत्येतत् अवश्य स्वीकर्तव्यं चेत् तदेव लक्षणं भवतु. अनुभवः इति अपनीयताम्. तदा किं भवति? यथार्थः यो यः भवति तस्य प्रमात्वं वक्तव्यम् इति आपतितम्. इदानीम् अनुभव इति स्मृतेर्निरासः. अनुभवः इति पदं यदि नास्ति तर्हि स्मृतेः अपि प्रमात्वं वक्तव्यं भवेत्. तत्र स्मृतिः प्रमा नास्ति इति शास्त्रे निश्चयः. स्मृतिः इत्युक्ते स्मरणम्. अनुभवेन यज्ञानं जायते तद् ज्ञानं स्मृतिरित्युच्यते. इदानीं कश्चन घटः दृष्टः, गौः दृष्टः, गृहं गत्वा अनन्तरं घटं स्मरामि, गां स्मरामि. तत्र स्मरणसमये अर्थः पदार्थः गौः न भवति, एवं घटो न भवति. एवञ्च अविद्यमानेपि अर्थे ज्ञानं यद्भवति तद् यथार्थो न भवति. यथार्थः इत्युक्ते अत्र वस्तु वर्तते, तदनुगुणम् इदं ज्ञानं मम जातम् इत्युक्ते तज्ज्ञानं यथार्थज्ञानं भवति. विनापि वस्तु तज्ज्ञानं यदि अस्माभिः गृह्यते स्मरणरूपेण, पूर्वं दृष्टम् इदानीं स्मरामि, गतवर्षे दृष्टम् इदानीं स्मरामि, इदानीं सपदार्थः अस्मिन् देशे अस्मिन् काले नास्ति चेदपि तस्य स्मरणं भवति. तादृशस्मरणस्य यथार्थत्वं नास्ति, यतः तत्र वस्तु नास्ति इत्युच्यते. तादृशस्थितौ केवलं यथार्थः इत्युक्ते अनुभवः नास्ति इत्युक्ते स्मरणांशेऽपि प्रमात्वं स्यात्. तदर्थं केवलम् अनुभवो नास्ति भो, यथार्थश्चापि स्यात् इति. एवञ्च स्मृतिः यथार्थः न भवति इति कृत्वा यथार्थानुभवः इति यदि लक्षणं क्रियते तदा स्मृत्यादीनां निराकरणं कर्तुं शक्यते. तर्हि अनुभवो नाम कः इत्युक्ते स्मृतिव्यतिरिक्तं ज्ञानम्. अनुभवः इत्येतत् इन्द्रियजन्यज्ञानम्. अनन्तरम् इन्द्रियजन्यज्ञानभिन्नं यज्ञानं भवति तत् स्मृतिः इत्युच्यते. चक्षुषा दृष्ट्वा इयं गौः इति ज्ञानम् अनुभवः. अनन्तरं गौरेव नास्ति, अत्र चक्षुषापि न गृह्यते, परं पूर्वगृहीतं बुद्धिस्थं स्मर्यते. तत् स्मरणापेक्षायां तत् स्मरणसमये अयं गौः इयं गौः इत्यादि व्यवहारः यः भवति तत्र वस्तु नास्ति इति कृत्वा यथार्थत्वं नास्ति इति स्मरणस्य अयथार्थत्वम् उक्तम्. एवञ्च अनुभवो नाम इन्द्रियजन्यज्ञानं, स्मृतिः अनुभवभिन्नं ज्ञानम्, अथवा अनुभवः स्मृतिभिन्नं ज्ञानम् अनुभवः, स्मृतिः अनुभवभिन्नज्ञानं स्मृतिः इत्येवं रीत्या लक्षणम् अत्र निरूप्यते. इतः परं करणम् इत्युक्ते किम् इति वक्तव्यम्. एतावत्पर्यन्तं प्रमाणम् इत्युक्ते प्रमाकरणं प्रमाणमित्युक्तं, प्रमा नाम यथार्थानुभवः इत्युक्तं. तत्र केवलं
अनुभवः इत्युक्ते दोषः उक्तः अयथार्थानुभवेपि प्रमात्वनिराकरणार्थं यथार्थविशेषणं स्थापनीयं। केवलं यथार्थः इत्युक्ते अनुभवो यत्र न भवति स्मरणादिषु तत्रापि प्रमात्वं भवति इति कृत्वा तन्निराकरणार्थम् अनुभवपदं स्थापनीयम् इति यथार्थत्वम् अनुभवत्वम् इति धर्मद्वयमपि लक्षणे निवेशनीयम् इति कृत्वा यथार्थानुभवः प्रमा इति लक्षणमुक्तम् इति शम्।